गायत्री कृष्ण जगदानुषभंगा सह बृहदुग्निः ककुशो देवी समयं दुर्वासनागा द्विपदाजा चतुष्पदा त्रिपदाजा चतुर्पदा विचन्दाजा चतुर्चन्दाः सोचेभिः समयं दुर्वासः स्तोमाः सह छन्दस आवृताः सह प्रमारिकया सप्तदेव्याः पूर्वे काम्बन्द मनुदृशधीरा अन्वाले वीरेरतो नरस्मिन्ना जजाग्रतो दूरमुदेति वन्दतु सुतशतदेवेति दूरङ्गमञ्ज्योतिकाञ्ज्योतिरेकन्तन्मे मनः शिवसङ्कल्पमस्तु जेन क्रमाण्यपसो मने कृणो जगे कृणवन्त विदधे कुरीराजत पूर्वं जगवन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु जत प्रज्ञानमुदधेतो धृतजोतिरन्तरमृतं प्रयासो जस्मानरिते किञ्चन